ॐ वक्रतुंड महाकाय कोटि सूर्य समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। अथ पुरुष सूक्तम्। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिग्वं सर्वतः स्पृष्ट्वा ततिष्ठदशाङ्गुलम् पुरुष एवेदग्वं सर्वं यद्भूतं यच्च भावयम् उतामृतत्वशेषानो यदन्येनातिरोहति एतावानस्य महिमा तो जयायांश्च पुरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपाद ऊर्ध्व उदयत् पुरुषः पादोऽस्येह भवत् पुनः ततो विश्वङ्गव्यक्रामत्शासनानसने अभि ततो विराट जायतो विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमि मतो पुरा तस्मात् यज्ञात् सर्वभूतः समृतं पृषदाज्ययं पशुंस्तां चक्रे वा यज्ञानारण्य ग्राम्याश्च ये तस्मात् यज्ञात् सर्वभूत ऋचः सामानि जगिरे छन्दाग्वंसि जगिरे तस्मात् यजुः तस्मात् जायत तस्माद्दश्वा अजायन्त ये केचोभयादत गावो हजगिरे तस्मात् जाता अजावय तं यज्ञं वर्हसि प्रोक्षण पुरुषं जातमग्नता तेन देवा अयजन्त साध्या ऋषयश्च ते यत पुरुषं व्यतदु कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादाहु चेते ब्राह्मणोऽस्य मुखमाशीर्बाहु राजन्यः कृतः उरु तदस्य यद्वैश्य पद्भ्याग्वं शूद्रो अजायत चन्द्रमा मनसो जातश्चक्षौ सूर्यो अजायत श्रोत्रार्धवायोश्च प्राणाश्च मुखाद्रग्निरजायत नाभ्या आसीदन्तरिक्षग्वं कृष्णोद्योषमवर्तत पद्भ्यां भूमिर्दृशा श्रोत्रार्थथा लोकाम् अकल्पयन् यत पुरुषेण हविषा देवायज्ञमतन्वत वशन्तो स्यासीदाज्यं ग्रीष्म ईद्म शरद्ववि सप्तस्याशन परिदय त्रिसप्तः समिधः कृता देवा यदज्ञं तन्वाना अवग्नन पुरुषं पशुं यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन तेहनाकं महिमानो शचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ सर्वेषां मङ्गलं भवतु लोकाः समस्ता सुखिनो भवन्तु।